येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दपारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः। इष्टुपसंख्यानवती शुद्धगणाविवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिर्वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते यस्य ग्रन्थकारेण। अथ पाणिनीयव्याकरणे प्रथमाध्यायस्य द्वितीयः पादः प्रारभ्यते। अत्र गाङ्कुटादिभ्यो यणङ् इति उपक्रम्य सूत्राणि करोति सूत्रकारः। तत्र अस्मिन् पादे बहूनि प्रकरणानि उक्तानि सन्ति। यथा आदौ तावत् निद्वद्भावप्रकरणं, तस्य अनन्तरमेव कित्वद्भावप्रकरणम्, एवम् उपक्रम्य ह्रस्वदीर्घप्लुतसंज्ञाविधानं करोति सूत्रकारः। आदौ तावत् गाङ्कुटादिभ्यः इणिङित् इति ङित्वं शास्ति, तदनन्तरम् असंयोगात् लिट् कित् इति कित्वं शास्ति, तत्र कित्वप्रकरणम् अनुगच्छति। तदनन्तरं ह्रस्वदीर्घप्लुतसंज्ञानां विधानं करोति, ऊकालोज्ह्रस्वदीर्घप्लुतः इति कृत्वा। तदनन्तरम् उदात्तादीनां संज्ञाविधानं करोति, उच्चैः उदात्तः, नीचैरनुदात्तः, समाहारस्वरितः इति कृत्वा तत्र स्वरप्रकरणम् आरब्धं भवति। एकश्रुतिः कुत्र भवति, अत्र संहितायां कथं व्यवहर्तव्यम् इत्यादिकं सर्वं तत्र स्वरप्रकरणे उक्तं वर्तते। तदनन्तरं कानिचन संज्ञासूत्राणि अपि उक्तानि सन्ति। उदाहरणार्थं तत्र प्रथमानिर्दिष्टं समास उपसर्जनम् इति उपसर्जनसंज्ञां शास्ति। तत्र एवं तत्र कानिचन संज्ञासूत्राणि अपि सन्ति। अस्य अनन्तरं प्रातिपदिकसंज्ञां शास्ति। प्रातिपदिकसंज्ञायाः एकं प्रकरणं वर्तते। अर्थपदधातुरप्रत्ययः प्रातिपदिकं कृत् तद्धितसमासाश्च ह्रस्वोनुपुंसके प्रातिपदिकस्य क्षम्यतां ह्रस्वोनुपुंसके कृत् तद्धितसमासाश्च तत् सूत्रद्वयं प्रातिपदिकसंज्ञाप्रकरणं। तदनन्तरं ह्रस्वविधानं, ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यारभ्य ह्रस्वविधानं शास्ति। तदनन्तरं व्यक्तिवद्भावः, लुपियुक्तवद् व्यक्तिवचने इति व्यक्तिवद्भावस्य प्रकरणं वर्तते। तदनन्तरम् अशिष्यप्रकरणं, तदशिष्यं संज्ञाप्रमाणत्वात् इति कृत्वा तत्र अशिष्यं शास्ति। अशिष्यं नाम एतावत्पर्यन्तं नाम इदं व्याकरणम् आदिमं व्याकरणं नास्ति, यतोहि पाणिनेः पूर्वमपि व्याकरणशास्त्रस्य प्रणेतारः आसन्, परन्तु तेषु यानि उक्तानि सन्ति तद् इदानीं तावत् प्रक्रान्तं नास्ति, अथवा तद् उपयोगाय नास्ति, अथवा इर्रिलेवेण्ट् इति यथा वदन्ति तथा। तादृशम् अशिष्यप्रकरणमिति एकं कृत्वा तत्र प्रकरणमेकं शास्ति सूत्रकारः। पूर्वं यदा आसीत् तथा इदानीं तस्य आवश्यकता नास्ति इति कृत्वा तत्र अशिष्यप्रकरणं शास्ति। तदशिष्यं संज्ञाप्रमाणत्वात् इति कृत्वा। तदनन्तरं किं करोति, एकवचनं द्विवचनं बहुवचनानां विधानं करोति। अत्र बहुत्र जातो एकवचनम् अथवा जातो बहुवचनम् इत्यादिकं कृत्वा अन्ते एकं प्रकरणम् एकशेषप्रकरणं। रामश्च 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 इति रामाः, वृक्षश्च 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 इति वृक्षाः इति यथा भवति तथा एकशेषप्रकरणमेकं शास्ति। एवं च कृत्वा तत्र एकादशानां प्रकरणानाम् उल्लेखः अस्मिन् पादे वर्तते। अस्मिन् पादे निद्वद्भावप्रकरणं, किद्वद्भावप्रकरणं, तदनन्तरं ह्रस्वदीर्घप्लुतसंज्ञानां विधानम्, उदात्तादिसंज्ञाविधानं, स्वरप्रकरणमिति कृत्वा तत्र एकादशानां प्रकरणानाम् उल्लेखः अस्मिन् पादे सूत्रकारः करोति, विषयान् प्रस्तौति। वैष्णव महोदय नमस्ते।
नमस्ते। एका अभ्यर्थना विद्यते, प्रार्थना विद्यते। एतस्य रेकार्डिंग् अवश्यं भविष्यति वा? क्षम्यतां क्षम्यतां न श्रुतम्। रेकार्डिंग एतस्य रेकार्डिंग भविष्यति किल? अस्तु, आम् अस्ति अस्ति, रेकार्डिङ्ग् भविष्यति। केनापि प्रेष्यते, तत्र व्योम मध्ये प्रेष्यते, अवश्यं प्रेष्यते। सत्यं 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 सत्यं, रेकार्डिङ्ग् कृत्वा तत्र प्रेष्यते। धन्यवादः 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 धन्यवादः। एवं च कृत्वा तत्र प्रकरणानाम् उल्लेखः अस्ति। इदानीं सूत्रं पश्यामः। ङित्वद्भाव कित्वद्भाव प्रकरणम्। अत्र किं किम् उक्तम्? अत्र कति सूत्राणि सन्ति यत्र ङिद्वद्भावः उच्यते, किद्वद्भावश्च उच्यते इति प्रकरणं पश्यामः। आदौ तावत् गाङ्गुटादिभ्यो यणङित् इति आदिमं सूत्रं, तदनन्तरं विज इट् इति सूत्रम्। अत्रापि ङिद्वद्भावः विधीयते। तदनन्तरं विभाषोर्णोः, अत्रापि ङिद् विधीयते। सार्वधातुकम् अपित्, अत्रापि ङित्वं विधीयते। असंयोगाल्लिट्कित् इत्यारभ्य कित्वत् विधानं क्रियते। असंयोगाल्लिट्कित् इन्दिभवतिभ्यां च मृड मृद गुद कुश क्लिश पदवसः क्वा रुद विद मुष ग्रहिस्वपि प्रच्छः संश्च इको झल् हलन्ताच्च लिङ्स् च वात्मनेपदेषु उश्च वागमः हनस्सिच यमोगन्धने विभाषोपयमने स्थाघोरिच्च नक्त्वासेट् निष्ठाशिं सुदिमदिक्षुतिधृशः मृषस्थितिक्षायाम् उदुपदाद्भावादिकर्मणोरन्यतरस्याम्। एतावत्पर्यन्तं किमस्ति? कित्वद्भावस्य अथवा ङित्वद्भावस्य कित्वद्भावस्य च प्रकरणम् उक्तं वर्तते। तदनन्तरं प्रकरणान्तरं भवति। एतानि सूत्राणि सन्ति यत्र ङित्वं विधीयते। आदौ तावत् चतुर्णां सूत्राणां मध्ये ङित्वद्विधानम्, अन्येषां सर्वेषां कित्वम् इति प्रकरणस्य अयं विभागः। आदिमं सूत्रं पश्यामः। गाङ्गुटादिभ्यो यणङित्। गाङ्गुटादिभ्यः अञित् णित् ङित् भवति। पदच्छेदः कथं? गाङ्गुटादिभ्यः इति पंचमे विभक्तिः एकवचनम्, अञित् अयिणित् अयिणित् इति न इत् न णित् इति अयिणित्। प्रथमा विभक्तिः एकवचनं, ङित् इति प्रथमा विभक्तिः एकवचनम्। अत्र ङित्वं विधीयते अथवा ङित्वद्भावः विधीयते। अत्र अतिदेशसूत्रमिदम् इति सर्वे व्याख्यानं कुर्वन्ति। अतिदेशसूत्रम् इत्युक्ते अतिदेशसूत्रं कथं भवति? एकम् अतिदेशसूत्रं स्मरन्ति वा? असंयोगात् लिट्कित् न अस्मिन्नेव प्रकरणे अस्ति। शुद्धम् अतिदेशसूत्रं कथं भवति? उदाहरणार्थम् आद्यन्तवत् एकस्मिन्, आद्यन्तवत् एकस्मिन् स्थानिवत् भावः। तत्र अतिदेशसूत्रस्य गमकं किं भवति इति चेत् तत्र वति प्रत्ययः भवति। एवं वा? वति प्रत्ययः तत्र उपयुक्तः भवति। सर्वत्र यत्र यत्र अतिदेशसूत्रं भवति तत्र वति प्रत्ययः उपयुक्तो भवति। सर्वत्र इति नियमः नास्ति। तदेव दर्शयितुम् अत्र ङित्वत् इति नोक्तम्। गाङ्गुटादिभ्यः ङित्वत् इति नोक्तं, केवलं ङित् इति उक्तं। तेन ङित्वत् भवति इति अर्थः गम्यते। सर्वत्र वति प्रत्ययेन निर्देशः कर्तव्यः इति नियमः नास्ति। क्वचित् विनापि वतिना तत्र अतिदेशसूत्रत्वं गम्यते। अवगतं वा? आं महोदय। अतिदेशः अयम्। गाङ् इति इङादेशो गृह्यते, न गाङ्गतौ। गाङ्गुटादिभ्यो यणङित् इति सूत्रं वर्तते। तत्र गाङ् इति पदस्य विवरणं दास्यति काशिकाकारः। कथम् इति चेत् अतिदेशः अयम्, इदं सूत्रम् अतिदेशसूत्रं। तदनन्तरं किं वर्णयति? गाङ् इति इङादेशो गृह्यते।
इङ् अध्ययने इति एकः धातुर्वर्तते तस्य गाङ् इति आदेशो भवति एकः गाङ् गतौ इत्यपि एकः धातुर्वर्तते अनयोर्मध्ये कस्य ग्रहणं कर्तव्यम् इङ्गादेशस्य गाङ् इत्यस्य ग्रहणं कर्तव्यं वा अथवा शुद्धः गाङ् गतौ इति धातुः पठ्यते खलु तस्य ग्रहणं कर्तव्यं वा इति चेत् अत्र व्याख्यानं करोति अत्र गाङ् गतौ इति धातोः ग्रहणं न कर्तव्यम् इङादेशस्य गाङ् इत्यस्य ग्रहणं कर्तव्यम् इति कथमिदं ज्ञायते इति तु अग्रे विस्तारः भवति ङकारस्य अनन्यार्थत्वात् गाङ् गतौ इत्यत्र योऽयं ङकारः वर्तते सः एतदर्थमेव उपयुक्तः वर्तते अत्र ग्रहणं यथा स्यात् इत्येवमर्थम् अत्र गाङ् इङ् आदेशस्य गाङ् इत्यस्य ङकारः किमर्थम् उपयुक्तः इति चेत् गाङ्कुटादिभ्यो यणङित् इत्यत्र अस्यैव ग्रहणं यथा स्यात् गाङ्गतौ इति धातोः ग्रहणं न स्यात् इत्येवमर्थम् इति तत् कथं भवति इति अग्रे स्पष्टीभवति गाङ् इति इङादेशो गृह्यते न गाङ्गतौ भ्वादिगणः इति ङकारस्य अनन्यार्थत्वात् एवं कुटादयोऽपि कुटकौटिल्ये इति धातोः आरभ्य इत्येतदारभ्य यावत् कुङ् शब्दे इति पर्यन्तम् एते कुटादयः एभ्यः गाङ् कुटादिभ्यः परे ये प्रत्ययाः कीदृशाः इत् भिन्नाः णित् भिन्नाश्च सन्ति ते ङितो भवन्ति नाम ङिद्वद् भवन्ति इत्यर्थः अवगतं वा महोदय उच्यताम् इङादेश कुत्र भवति महोदय इङ् इत्यस्य धातोः गाङ् इति आदेशो भवति इङ् इति धातुः वर्तते इङ् अध्ययने इति धातुः तस्य धातोः गाङ् इति आदेशः भवति कुत्र भवति अष्टाध्यायी वर्तते वा आं महोदय कृपया पश्यन्तु द्वितीयाध्यायस्य चतुर्थे पादे एकं सूत्रं वर्तते एनोगा लुङि नौ गमनबोधने सनिच इङश्च सनिच अस्य अनन्तरम् इङश्च गाङ् लिटि विभाषा लुङ् लिङोः इति सूत्रं लब्धं वा द्वितीयाध्यायस्य चतुर्थे पादे 48 हाँ इङश्च गाङ् लिटि विभाषा लुङ् लिङोः इति सूत्रम् तत्र इङः इति अनुवर्तते गाङ् लिटि इत्यस्मिन् सूत्रे अस्तु गाङ् लिटि इत्यस्मिन् सूत्रे इङः इति अनुवर्तते इङः गाङ् आदेशो भवति कदा लिटि परतः एवमेव विभाषा लुङ् लृङ् अनयोः प्रयोः किं भवति विकल्पेन इङ् इत्यस्य गाङ् आदेशो भवति इति उच्यते एताभ्यां सूत्राभ्यां यः इङ् इत्यस्य गाङ् इति आदेशः भवति तादृशस्य गाङः एव अथवा तस्य गाङः एव ग्रहणं कर्तव्यं गाङ्कुटादिभ्यो यणङित् इत्यत्र गाङ् इति धातोः ग्रहणं न कर्तव्यम् अस्तु अवगतं वा अत्र नियमः तावत् उल्लङ्घ्यते एकः नियमः वर्तते कः असौ प्रतिपदोक्तपरिभाषा लाक्षणिक लक्षणप्रतिपदोक्तपरिभाषायाः उल्लङ्घनम् अत्र क्रियते स्मर्यते वा लक्षणप्रतिपदोक्तपरिभाषा इदानीम् इङ् इति धातोः विधीयमानः गाङ् आदेशः कीदृशः अस्ति इति चेत् लक्षणादागतः अस्ति एवं वा सूत्रात् प्राप्तः अयं गाङ् आदेशः एकः शुद्धः वर्तते गाङ् गतौ इति धातुः सः साक्षात् उच्चारितः इत्युक्ते प्रतिपदोक्तः
एवं इङादेशस्यापि गाङ् इति रूपम् एवं गाङ् इति धातोरपि गाङ् इति रूपम् अनयोर्मध्ये गाङ्गुटादिभ्यो इणिङ् इत्यत्र कस्य ग्रहणं कर्तव्यम् एवम् उभयोः सन्निवेशे कस्य ग्रहणं कर्तव्यं शुद्धस्य गाङ् इति प्रतिपदोक्तस्य ग्रहणं कर्तव्यं वा अथवा लक्षणात् प्राप्तस्य सूत्रात् प्राप्तस्य गाङ् आदेशस्य ग्रहणं कर्तव्यं वा परिभाषाम् यदि वयम् अनुसरामः तदा तु गाङ्गतो इत्यस्यैव ग्रहणं कर्तव्यम् एवं वा प्रतिपदोक्तम् इङादेशस्य यः गाङ् अस्ति स तु लाक्षणिकः तस्य ग्रहणं वस्तुतः नैव करणीयम् एवं वा एवं स्थिते अपि अत्र विशेषतः व्याख्यानं क्रियते न तथा न अत्र तु यद्यपि प्रतिपदोक्तः गाङ्गतौ इति धातुः परन्तु तस्य ग्रहणं न कर्तव्यं शुद्धस्य ग्रहणं न भवति आदेशस्य इङादेशो यः गाङ् तस्यैव ग्रहणं कर्तव्यम् इति एवं परिभाषायाः उल्लङ्घने काचित् प्रबलः हेतुः प्रदर्शनीयः भवति एवं वा किमपि प्रबलं कारणं प्रदर्शनीयं नो चेत् परिभाषायाः उल्लङ्घने किमपि मानं नास्ति अतः तत् उच्यते अत्र तत् कारणं किं कुतः अस्य परिभाषायाः उल्लङ्घनं क्रियते इति चेत् ङकारस्य अनन्यार्थत्वात् अयं गाङ् इति आदेशे यं ङकारः क्रियते खलु स गाङ् इति ङकारः एतदर्थमेव क्रियते गाङ्गतौ इति धातोः ग्रहणं न स्यात् गाङ्कुटादिभ्यो इणिङ् इत्यत्र अस्यैव आदेशस्यैव गाङ् इत्यस्य ग्रहणं स्यात् इत्येवमर्थं ङकारः क्रियते इति तत्र कारणमुच्यते ङकारस्य अनन्यार्थत्वात् इति अन्यं प्रयोजनं नास्ति अतः तदेव ग्रहणमेव प्रयोजनम् इति ङकारस्य आसञ्जनं यदस्ति तत् अत्र मानम् इति उच्यते स कथं भवति इति अग्रे स्फुटीभवति कुटादिभ्यः अपि परे ये इत् प्रत्ययाः णित् प्रत्ययाश्च भिन्नाः इतः भिन्नाः णितः भिन्नाः प्रत्ययाः ये भवन्ति ते ङितो भवन्ति इत्युक्ते ते ङित्संज्ञकाः भवन्ति इति न ङित्वत् भवन्ति इत्यर्थः अवगतं वा अत्र अतिदेशसूत्रम् इत्येव अङ्गीकर्तव्यं नो चेत् बहवः दोषाः भवन्ति तदपि वर्ण्यते अग्रे इति अत्र वृत्तिः अतिदेशः अयं गाङ् इति इङादेशो गृह्यते न गाङ्गतौ इति ङकारस्य अनन्यार्थत्वात् कुटादयोऽपि कुटकौटिल्ये इत्येतदारभ्य यावत् कुङ् शब्दे इति एभ्यः गाङ्कुटादिभ्यः परे अयिणतः प्रत्ययाः ङितो भवन्ति ङिद्वत् भवन्ति इत्यर्थः अत्र शास्त्रे गाङ् इति इङ् अध्ययने इत्यस्य इङश्च गाङ् लिटे विभाषा लुङ्निर्मोः इत्येतैः यः गाङ् आदेशः स एकः अन्यः गाङ्गतौ इति शुद्धः पठितः स अपरः एवम् उभयोः सम्भवे कस्य ग्रहणं कर्तव्यम् अनयोर्मध्ये इङादेशस्य गाङ्ः इह ग्रहणं न तु गाङ् इति धातोः किमर्थं गाङ्ः ङित्वम् एतदर्थमेव इति कारणं कथं भवति इङादेशस्य गाङ्ः ङित्करणं यदस्ति इङ् इति अस्ति खलु धातुः इङ् अध्ययने इति धातुः तस्य स्थाने गाङ् इति आदेशः क्रियते गाङ् इति आदेशः क्रियते गाङ् आदेशः कीदृशः स्यात् सर्वादेशो भवति एवं वा वस्तुतः अत्र ङिच्च इति अन्त्यादेशो न भवति अन्त्यादेशस्य तत् प्रयोजनं नास्ति यतोहि इकारः एक एव अस्ति अन्त्यादेशो वा भवतु सर्वादेशो वा भवतु इ इति एक एव अस्ति एवं वा गाङ्ः ङित्करणस्य किं प्रयोजनम् इति चेत् अलोन्त्यस्य ङिच्च इति अन्त्यादेशो यथा स्यात् इति वर्णयति कश्चित् तथा वा वस्तुतः तत् प्रयोजनं नास्ति कुतः यतोहि धातुः स्थानी एकवर्णात्मकः इ तस्य स्थाने विधीयमानः यदि अन्त्यादेशो वा सर्वादेशो वा भवतु सर्वस्य इकारस्य एव स्थाने गा इति आदेशो भवति
अतः ङित्करणस्य अन्त्यादेशसम्पादनम् इति प्रयोजनं नास्ति। एवं वा? आम् हा। अस्तु तर्हि अन्यत् किं प्रयोजनमस्ति ङकारस्य इत्करणस्य? ङकारस्य इत्करणेन किं किं भवति? एकस्तावत् अन्त्यादेशः। अस्मिन् शास्त्रे ङकारस्य इत्करणेन किं किं सिद्ध्यति? आत्मनेपद आत्मनेपदं सिद्ध्यति। इदानीम् इङ् इति धातुः कीदृशः? इङ् अनुदात्तङ्गित आत्मनेपदम्। अनुदात्तङ्गितः इति ङित् अस्ति खलु इङ्। इङ् इति धातुः ङित् अस्ति। तस्य स्थाने विधीयमानः गा आदेशः सोऽपिङिदेव भवति खलु। अथवा यदि धातुः आत्मनेपदी वर्तते तत्स्थाने विधीयमानः आदेशः तस्मादपि आत्मनेपदमेव भवति खलु स्थानिवद्भावेन। यदि कश्चित् भ्राम्येत, यदि अयं ङकारः यः आसक्तः वर्तते गाङ् इत्यत्र आदेशे योऽयं ङकारः वर्तते स किमर्थम् अस्ति इति चेत् अन्त्यादेशसम्पादनार्थम् इति तु नास्ति। तर्हि आत्मनेपदसिद्ध्यर्थम् इति कश्चित् समाधानं वदति। गाङः ङित्करणं किमर्थम्? इङ् इत्यत्रैव ङित् अस्ति खलु, किमर्थं गाङ् अपि ङित् क्रियते इति पृच्छकः पृच्छति। तस्य समाधानम् आत्मनेपदसिद्ध्यर्थम् इति वदति। अरे गाङ् इति धातोरपि आत्मनेपदं भवेत् इत्येवमर्थं गाङ् इत्यत्र ङकारः इत्संज्ञकः वर्तते इति कश्चित् समाधानं वदेत्। तं प्रति अह स्थानिवद्भावेनापि सिद्ध्यति। गाङः ङित्करणम् आत्मनेपदसम्पादनार्थम् इति चेत् तद्मास्तु। विनापि ङकारेण अत्र आत्मनेपदं भवति। गा इति आदेशे कृते अपि आत्मनेपदमेव भवति। कुतः इति चेत् यतोहि तस्य धातुः अथवा तस्य स्थाने इङ् सः ङित् अस्ति। इङ् इति धातुः आत्मनेपदी अस्ति इति कारणेन तत्स्थाने विधीयमानः आदेशः सोऽपि आत्मनेपदी भवति, स्थानिवद्भावेनापि सिद्ध्यति। अतः समाधाता वदति अस्तु तर्हि गाङः ङित्करणम् एतदर्थं नास्ति। किमर्थम्? आत्मनेपदसम्पादनार्थं नास्ति। तर्हि अस्तु तर्हि गाङ्कुटादिभ्यः इत्यत्र अस्यैव ग्रहणं यथा स्यात् इति ङित् क्रियते। गाङ् इति उच्चारितः खलु अत्र आदेशे। इङश्च गाङ् लिटि इत्यत्र गाङ् इति स्वरूपेण आदेशः किमर्थम् इति चेत् अत्र गाङ्कुटादिभ्यो यणिङित् इत्यत्र अस्यैव गाङः ग्रहणं यथा स्यात् गाङ्गतो इति धातोः ग्रहणं न स्यात् इत्येवमर्थं कृतम्। अस्तु तर्हि गाङ्कुटादिभ्यः इत्यत्र गाङ्कुटादिभ्यो णिङित् इत्यत्र अस्यैव ग्रहणं यथा स्यात् इति ङित् क्रियते। गाङ् इत्यस्य ङित्करणं क्रियते। तेन स्वरूपलाभः भवति। गाङ् इत्युक्ते इङादेशः गाङ् इति। एवं वा? अस्तु महोदय। इदानीं पुनः वदति गाङ्कुटादिसूत्रे गाङ्गतो इति धातोरपि ग्रहणं कुतो न? सोऽपि हि गाङ्। यथा आदेशः एकः गाङ् एवं स्वयं धातुपाठेऽपि एकः गाङ् वर्तते खलु गाङ्गतौ। उभयोः ग्रहणं कुतो न भवति? यथा अत्र गाङ् वर्तते आदेशः गाङ् एवं धातुरपि गाङ् वर्तते। उभयोः ग्रहणं कुतो न स्यात्? यतोहि सोऽपि गाङ् इत्येव अस्ति इति चेत् तस्य समाधानं वदति गाङ्गतौ इत्यत्र विद्यमानः ङकारः आत्मनेपदसिद्धये चित्रितार्थः। एवं वा? गाङ्गतौ इति धातोः योऽयं ङकारः विद्यते स किमर्थमस्ति इति चेत् गा इति धातोः आत्मनेपदं यथा स्यात् इत्येवमर्थम् अस्ति। एवं वा? परन्तु आदेशः यः गाङ् अस्ति अत्र विद्यमानः ङकारः किमर्थमस्ति? आत्मनेपदसम्पादनार्थमस्ति वा इति चेत् न। आत्मनेपदं तु स्थानिवद्भावेनापि भवति। एवं वा? अत्र गाङ्गतौ इत्यत्र धातोः मध्ये यः ङकारः सः आत्मनेपदसम्पादनार्थम् अस्ति इति कारणेन सः ङकारः चरितार्थः। परन्तु
इङादेशस्य गाङ् इत्यत्र यः ङकारः वर्तते सः ङकारः कुत्रापि चरितार्थः नास्ति, तस्य किमपि प्रयोजनं नास्ति। आत्मनेपदं तु स्थानिवद्भावात् भवति, अस्य ङकारस्य किमपि प्रयोजनमेव नास्ति। गाङ्गतौ इत्यत्र विद्यमानः ङकारः आत्मनेपदसिद्धये चरितार्थः। गाङ्गादेशस्य ङकारस्य न किञ्चित् प्रयोजनम् अन्यत् गाङ्गुटादिभ्यः इत्यत्र ग्रहणं विना। गाङ्गुटादिभ्यो यणित् इत्यत्र यदि अस्यापि ग्रहणं न स्यात् तर्हि गाङ्गः ङित्करणं व्यर्थम्। एवं वा? आम् आम्। आदेशस्य गाङ्गः यदि ग्रहणम् अथवा तेनैव सह गाङ् इति धातोरपि ग्रहणं भवति तर्हि गाङ् इत्यस्य केवलस्य ग्रहणं तु नास्ति, ङित्करणं व्यर्थं भवति इति यथा कथञ्चित् साधयति वृत्तिकारः। वृत्तिकारः एव। अवगतं वा? अवगतम्। ङित्करणं गाङ्कुटादिभ्यो यणित् इत्यत्र अस्यैव ग्रहणं यथा स्यात् इत्येवमर्थं गाङ्गः ङित्करणं कृतम्। आत्मनेपदसिद्धिः अथवा अनेकालिः सर्वस्य यदि बाधनम् इति तत् प्रयोजनं नास्ति ङित्करणस्य। केवलम् अत्र अस्यैव गाङ्कुटादिभ्यो यणित् इत्यत्र इङादेशस्य गाङ्गः एव ग्रहणं यथा स्यात् इत्येवमर्थं ङित्करणं क्रियते इति। अवगतं वा? आम्। इदानीं गाङ्कुटादिभ्यो यणित् इत्यस्य उदाहरणानि पश्यामः। गाङ् इति धातुः अथवा गाङ् इति इङादेशः गाङ्, तस्मात् परे ये इत् प्रत्ययाः णित् प्रत्ययाश्च तेभ्यः भिन्नाः ये प्रत्ययाः सन्ति तेषां ङित्वं विधीयते। तस्य उदाहरणम् अध्यगीष्ट अध्यगीषाताम् अध्यगीषत इति रूपाणि। कस्य लकारस्य इदं रूपम्? अध्यगीष्ट लुङ्लकारस्य। लुङ्लकारस्य। धातुः इङ्, इङ्गध्ययने इति धातोः लुङ्लकारस्य इदं रूपम् अध्यगीष्ट अध्यगीषाताम् अध्यगीषत इति रूपम्। एवं कुटादिभ्यः परे ये इत्यणित् भिन्नाः प्रत्ययाः ते ङितो भवन्ति अथवा ङिद्वद् भवन्ति इति उदाहरणं कुटिता कुटितं कुटितव्यं। कुट इति धातुः, तस्मादनन्तरम् इडादि त्रिच् इत्यनित् भिन्नाः सन्ति वा? अयं त्रिच् प्रत्ययः ङित्तपि नास्ति णित्तपि नास्ति, अतः किं भवति? ङिद्वद् भवति। ङिद्वद्भावेन उपधागुणो न भवति। कोटिता कोटितुं कोटितव्यम् इति न भवति, कुटिता कुटितुं कुटितव्यम् इत्येव भवति। एवम् उत्पुटिता उत्पुटितुम् उत्पुटितव्यम् इति पुटधातुः कुट पुट लुट इति एवं तेषां धातूनां क्रमः। अध्यगीष्ट इति एकं शब्दं प्रक्रियातः अवगच्छामः। अधिपूर्वक इङ् इति धातुः लुङ्लकारः। एवं स्थितिः। अधिपूर्वकस्य इङ् इति धातुः, अयम् इङ् धातुः प्रायेण अधिपूर्वः। शुद्धः इङ् इति धातुः प्रयोगः न भवति, धातुः प्रयोगः न भवति केवलस्य। अधिपूर्वकस्यैव इङः प्रयोगः दृष्टः बहुत्र। एवं च अधि इङ् लुङ् इति एवं स्थिते विभाषा लुङ् लिङ्गोः इति सूत्रमस्ति। तेन किं भवति? विकल्पेन गाङ् इति आदेशो भवति। इङ् इत्यस्य गाङ् आदेशः भवति। लुङ्लकारस्य स्थाने आत्मनेपदसंज्ञकः त, मध्ये सिच्। एवं स्थितिः। अधि गाङ् सिच् त। इदानीम् आर्धातुकस्य डबलादेः इति सिचः इडागमो भवति। मध्ये आदौ तावत् अडागमश्च भवति लुङ् लङ् लिङ्षु अडुदात्तः। अधि अट् गा इट् सिच् त इति स्थितिः। इदानीम् अस्य इडादि सिचः किं भवति? गाङ्कुटादिभ्यो यणङित् इति सूत्रम्। गाङ्कुटादिभ्यो यणङित् इति सिचः ङित्वादिदेशः। इडादि सिच् किं भवति? ङिद्वद् भवति इति उच्यते। ङिद्वद् भवति तेन कः लाभः? यतोहि अत्र गुणस्य प्रसक्तिरेव नास्ति खलु। आकारस्य गुणः अस्ति वा?
नास्ति। नास्ति। तर्हि ङित्वं किमर्थम् इति चेत् घूमास्थागापा जहाति सां हलि हलि इति एकं सूत्रं वर्तते। इति एतेषां घू मा स्था गा पा हा इति एतेषां धातूनां किं भवति हलादौ कितिङ् इति किं भवति हलादि हलादौ ओ इडागमः मया अन्यथा लिखितः तत्र नास्ति इडागमः नास्ति क्षम्यताम् इडागमः नास्ति इडागमः नास्ति धातुः अनिट् अस्ति क्षम्यतां हलादौ कितिङ् इति किं भवति गा इत्यस्य किं भवति ईकारादेशो भवति हलादौ कितिङ् इति इदानीं गाङ्कुटादिभ्यो यणित् इति सूत्रेण अयं सिच् प्रत्ययः कीदृशः जातः इदानीं ङित् अस्ति ङित्वत् अस्ति इति कारणेन अस्मिन् ङिति परे गा इत्यस्य ईकारादेशो भवति अनयोर्मध्ये अधि अट् अनयोर्मध्ये यणादेशः अध्य गा स त अध्यगी अत्रापि पुनः इडागमः लिखितः क्षम्यतां दोषः अध्यगीष्ट इति आदेशप्रत्ययोः ष्टुनाष्टुः अध्यगीष्ट अध्यगीष्ट अध्यगीशाताम् अध्यगीशत इति रूपम् अवगतं वा अवगतम् कथं भवन्ति रूपाणि अध्यगीष्ट अध्यगीशाताम् अध्यगीशत अध्यगीष्ठाः अध्यगीशाथाम् अध्यगीढ्वम् अध्यगीषि अध्यगीष्वहि अध्यगीष्महि भवता किं करणीयम् इति चेत् यदा गाङ् इति आदेशो न भवति तदा इङध्ययने इति धातोः लुङ्लकारे किं भवति रूपम् इति वक्तव्यम् अथवा प्रेषणीयं लिखित्वा प्रेषयन्तु भवतु वा गाङ् इति आदेशे कृते इदं रूपम् अध्यगीष्ट अध्यगीषताम् अध्यगीषत सूत्रं किमस्ति विभाषा लुङ्लृगोः इति सूत्रम् इत्युक्ते विकल्पेन गाङ् आदेशो भवति एकस्मिन् पक्षे गाङ् भवति अन्यस्मिन् पक्षे इङ् इत्येव भवति यस्मिन् पक्षे गाङ् आदेशो नास्ति तस्मिन् पक्षे लुङ्लकारः कथं भवति इङ् धातोः इति लिखित्वा प्रेषयन्तु अस्तु भवतु वा यदि शक्यते तर्हि प्रक्रियामपि तेनैव सह अस्तु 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 अग्रे प्रत्युदाहरणानि ऐणित् इति किं यदि ईत् णित् नास्ति तदा किं भवति गाङ्कुटादिभ्यः परे सर्वे प्रत्ययाः ङिद्वत् भवन्ति इति सूत्रार्थः स्यात् एवं वा ङित् भिन्नाः णित् भिन्नाश्च ये प्रत्ययाः ते एव ङिद्वत् भवन्ति यदि प्रत्ययः ङित् अस्ति अथवा णित् अस्ति तर्हि किं न भवति ङित्वं न भवति ङिद्वत् न भवति उदाहरणं प्रदर्शयति उत्कोटयति उत्कोटयति इत्यत्र उत्पूर्वकस्य कुटकौटिल्ये धातोः णिच् णिच् प्रत्ययः णित् अस्ति अतः ङिद्वद् न भवति अतः अत्र लघुपदगुणः सिद्ध्यति उत्कोटयति इत्येव भवति न तु उत्कुटयति इति अवगतं वा आम् उच्चुकोटः उच्चुकोट क्षम्यताम् अत्र विसर्गः नास्ति उच्चुकोट मुद्रणदोषः उच्चुकोट उच्चुकोट इति लिट्लकारस्य प्रथमपुरुषस्य एकवचनं चुकोट चुकोट चुकुटतुः चुकुटुः इति एवं रूपं चुकोट इति रूपम् उच्चुकोट उच्चुकोट अत्र नल् णित् अस्ति इति कारणेन अत्रापि पुनः ङिद्वद्भावः नास्ति अवगतं वा अग्रे उत्कोटकः उत्कोटकः अत्र कः प्रत्ययः नुल् प्रत्यय नुल् प्रत्ययः नुल् प्रत्यय नुल् कीदृशः अस्ति
नित् प्रत्यय अतः नित् प्रत्यय निद्वत् न भवति। अग्रे उत्कोटो वर्तते, उत्कोटः वर्तते, उत्कोटः इत्यत्र कः प्रत्ययः? न प्रत्यय घञ् प्रत्ययः। हाँ घञ् प्रत्यय घञ् प्रत्ययः कीदृशः अस्ति? नित्वत् इत् अस्ति, नित् अस्ति प्रवर्गपञ्चमः इत्संज्ञकः अस्ति नित् अस्ति घञ्। अतः इत् अस्ति इति कारणेन इदं ङिद्वत् न भवति, अयं प्रत्ययः ङिद्वत् न भवति। अतः उत्कुटो वर्तते इति न भवति, उत्कोटो वर्तते इत्येव। अवगतं वा? आम् उत्कोट इत्यत्र निच्, उच्चुकोट इत्यत्र नल्, उत्कोटकः ण्वुल्, उत्कोटो वर्तते इत्यत्र घञ्। अस्तु, इदम् एकं वार्तिकम् अत्र पठ्यते अस्मिन् सूत्रे। किं तत्? व्यचेः कुटादित्वम् अनसीति वक्तव्यम्। व्यच परिभाषणे इति एकः धातुर्वर्तते, व्यक्तीकरणे, व्यच व्यक्तीकरणे इति कुटादिभ्यः प्राक् एकः धातुः पठ्यते। सः कुटादित्वं कुटादौ नास्ति इति कारणेन तस्य कुटादित्वं वक्तव्यं। कुत्र? अनसि असुन् इति एकः प्रत्ययः वर्तते, औणादिकः। औणादिकः एकः असुन् इति प्रत्ययः वर्तते। तम् एकं विहाय अन्यत्र सर्वत्र व्यचधातोः कुटादित्वं वक्तव्यम्। इत्युक्ते असुन् प्रत्ययम् एकं वर्जयित्वा अन्यत्र सर्वत्र व्यचधातोः ये विधीयमानाः प्रत्ययाः सन्ति ते सर्वे ङिद्वत् भवन्ति इत्यर्थः। सरि, अन्यथा उक्तं। व्यचधातोः परे ये इतिनित् भिन्नाः प्रत्ययाः ते ङिद्वत् भवन्ति, अनसि इति वक्तव्यम्। पश्यामः। सर्वधातुभ्यः असुन् इति औणादिकः असुन्, तदितरेषां ङित्वम् अनेन भवति। ओ क्षम्यताम्, आदौ उक्तमेव साधु। असुन् प्रत्ययम् एकं वर्जयित्वा, असुन् प्रत्ययमेकं वर्जयित्वा अन्ये सर्वेपि प्रत्ययाः ङिद्वत् भवन्ति इति वक्तव्यम्। अवगतं वा? व्यचधातोः यदि त्रिच् प्रत्ययः क्रियते, व्यचधातोः त्रिच् प्रत्ययः, रूपं किं भवति? विचिता इति रूपं। व्यचधातोः त्रिच् प्रत्यये कृते तस्य ङित्वम् अनेन वार्तिकेन प्रापितम्। एवं वा? व्यचधातोः परे त्रिच् प्रत्ययः, तस्य त्रिच् प्रत्ययस्य ङित्वम् अनेन वार्तिकेन कृतम्। इदानीं ङित्वे कृते किं भवति? व्यचधातोः सम्प्रसारणं भवति। ग्रहिज्या वयिव्यधि वष्टि विचति, विचति इति शब्दः व्यचधातोरेव। व्यचधातोः विचति इति रूपं। व्यचधातोः सम्प्रसारणं भवति कदा? इडादौ त्रिच् प्रत्यये परे। तेन व्यच इति यकारस्य सम्प्रसारणे कृते विच् इति रूपं धातोः। विच् ईता विचिता, विचितुं, विचितव्यम् इति। अवगतं वा? व्यचधातोः कुटादित्वं वक्तव्यम्, इत्येन ङिद्वद्भावः सिद्ध्यति। कदा न भवति ङिद्वद्भावः इति चेत् असुन् प्रत्ययः यदा परे भवति तदा न भवति, अन्येषु प्रत्ययेषु परेषु ङिद्वद्भावः विधीयते। अनसीति किम्? उरुव्यचाः इति। उरुव्यचाः इति वैदिकप्रयोगः। तत्र व्यचधातोः असुन् प्रत्ययः, अस्य असुन् प्रत्ययस्य अस् इति अवशिष्यते, तस्य नकारस्य विसर्गः असन्तः अस्ति इति कारणेन उपधायाः दीर्घः, उरुव्यचाः इति रूपम्। अत्र यकारस्य सम्प्रसारणं न भवति, तदेव प्रयोजनम्। अवगतं वा? आम्। गाङ्गुटादिभ्यो यणङित् इति सूत्रमत्र सम्पन्नं भवति। गाङ्गुटादिभ्यो यणङित्। अस्य अनन्तरं विचयिट् इति एकं सूत्रम्।
महोदय अयम् अयं निमित्तातिदेशम् इति वक्तुं शक्यते वा? अतिदेशानां मध्ये वा? अत्र निमित्तातिदेशः इति वा? तथा कार्यातिदेश एव, कार्यमेव अतिदिश्यते। वस्तुतः ङिद्वद्विधानेन किं भवति? प्राधान्यात् कार्यातिदेशः। ङिति परे यानि कार्याणि भवन्ति तानि अतिदिश्यन्ते। एवम्, अस्तु अस्तु। अथवा निमित्तातिदेशोऽपि भवितुं शक्यते, दोषः नास्ति। वस्तुतः सर्वे अतिदेशाः कार्यार्थमेव उपयुक्ताः। व्यपदेशादिदेशं वर्जयित्वा तत्रापि कार्यमेव प्रधानं, प्राधान्येन तत्रापि कार्यमेव उपलक्ष्यते। अस्तु। इदानीं विजयिट्, ओविजि इति एकः धातुर्वर्तते। तस्मात् परे इडादिप्रत्ययः ङिद्वद् भवति इति वक्तव्यमस्ति। अतः विजयिट्। पदच्छेदः विजः, पंचमी विभक्ति एकवचनम्, इट् इति प्रथमा विभक्तिः एकवचनं। कः अनुवृत्तिः इति चेत् किम् अनुवर्तते? ङित् इति अनुवर्तते। विजः इट् ङित् भवति इत्यर्थः। ओविजि भयचलनयोः इति एकः धातुः। अस्मात् परः इडादिप्रत्ययः ङिद्वद् भवति। ङिद् भवति अथवा ङिद्वद् भवति। ओविजि धातोः किम् अवशिष्यते? विज्। विज् इति धातोः परे यः इडादिप्रत्ययः सः ङिद् भवति इति उक्तम्। उदाहरणं किं भवति? उद्विजिता, उद्विजितुम्, उद्विजितव्यम् इति। उत्पूर्वक विजधातुः इडादि त्रिच्। यदि इदं सूत्रं न स्यात् तर्हि रूपं किं स्यात् तस्य? उद्वेजिता इति स्यात्। उद्वेजिता इति नेष्यते, उद्विजिता इत्येव इष्यते। अतः उद्विजिता, उद्विजितुम्, उद्विजितव्यम्। उद्वेगः इति शब्दः श्रूयते वा? उद्वेगः, उद्वेगः अस्यैव धातोः रूपं तत्। उत्पूर्वक विजधातोः घञ् प्रत्ययः कृतः। अयं घञ् प्रत्ययः इडादिः नास्ति, अतः तत्र गुणो भवति। यदि इडादिप्रत्ययः स्यात् तर्हि गुणनिषेधः एव। घञ् प्रत्ययः इडादिर्नास्ति, अतः उद्वेगः इति जकारस्य कुत्वमपि भवति। चचोः कुघिण्यतोः इति सूत्रे उद्वेगः इत्युक्ते भयः, भयम् इति। उद्विग्नः, उद्वेगः इति सर्वं श्रुतं स्यात्। उद्विजिता, उद्विजितुम्, उद्विजितव्यम् इति उदाहरणानि। इडादि इति किमर्थम् उच्यते? अतः उक्तम् उद्वेजनम्, उद्वेजनीयम्। अत्र उद्वेजनम् इत्यत्र कः प्रत्ययः? ल्युट्। अनादेशो भवति, अजादिरस्ति, इडादिर्नास्ति, अतः गुणो भवति। उद्वेजनीयम् इत्यत्र अनीयर् प्रत्ययः भवतु। उद्वेजनम्, उद्वेजनीयम्। एतेन इदानीम् एकः प्रश्नः आयाति। विजय इट् इति सूत्रम्, एवं वा? अत्र उत्तमपुरुषस्य एकवचनस्य इटः ग्रहणं कस्मान्न भवति इति प्रश्नः। विज इति धातोः इट् इति उच्यते खलु। विज धातोः उत्तरस्य इडादिप्रत्ययः ङिद्वद् भवति इति वृत्तिकारेण उक्तम्। इडादिप्रत्ययः इति इट् इति कृते इट् इति शब्देन इडागमः स्वीकृतः। वस्तुतः विजधातोः परे आत्मनेपद उत्तमपुरुषस्य एकवचनम् यदस्ति इड् बहिमहि, तस्य इट् प्रत्ययस्य ग्रहणं कुतो न भवति? अतः उत्तमपुरुषस्य एकवचनस्य इटः ग्रहणं कस्मान्न भवति इति प्रश्नः कृतः। समाधानं वदति सार्वधातुकमपि इत्यनेनैव तस्य ङित्वं सिद्धत्वात्, ङित्वस्य सिद्धत्वात् वस्तुतः। अरे ङित्वं तावत् कित्वं नास्ति, ङित्वं सार्वधातुकम् अपित् इति सूत्रेणैव तस्य ङित्वं सिद्ध्यति खलु।
अयम् इट् इति प्रत्ययः कीदृशः अस्ति? पित् नास्ति, सार्वधातुकसंज्ञकः अस्ति। अतः तस्य सार्वधातुकम् अपित् इत्यनेनैव सूत्रेण ङित्वे सिद्धे इदं सूत्रं किमर्थं वक्तव्यं? विज इट् इति अस्ति वा? आम् आम्। एवम् अन्यथा सिद्धे इट् प्रत्ययस्य ङित्वम् अन्यथा सिद्धं वर्तते। अतः अत्र विज इट् इति शब्देन विज इट् इति सूत्रे इट् पदेन इडागमः ग्राह्यः इति सिद्धान्ती वदति। पृच्छकः किं पृच्छति? उत्तमपुरुषस्य एकवचनस्य इट् इति शब्दस्य ग्रहणं कस्मान्न भवति इति पृष्टे एवं समाधानं करोति। ङित्वं तावत् सार्वधातुकमपित् इत्यनेनैव तस्य ङित्वस्य सिद्धत्वात्। नैतदस्ति इति पुनः आशङ्कां करोति। यत्र हि तेन न सिद्ध्यति तत्र उत्तमपुरुषस्य एकवचनस्य ङित्वविधानार्थम् इट् ग्रहणं स्यात्। विज इट् इति सूत्रं तावत् यत्र यत्र सार्वधातुकमपित् इति गच्छति तत्र तु तेन सिद्ध्यति। यत्र सार्वधातुकमपित् इति सूत्रं न गच्छति तत्र विद्यमानस्य उत्तमपुरुषस्य एकवचनस्य इट् इति प्रत्ययस्य ङित्वम् अनेन स्यात् इति भवेत् इदं सूत्रम्। कुत्र अस्ति तादृशः? यत्र सार्वधातुकमपित् इति न गच्छति, क्वच तेन न सिद्ध्यति। आर्धधातुके आशिषि लिङि आशीर्लिङ्लकारः कीदृशः अस्ति? आर्धधातुकसंज्ञकः अस्ति। स्मर्यते वा? आम्। लकाराः सार्वधातुकाः एवं आर्धधातुकाः इति कृत्वा तत्र विभागः कृतः। एवं वा? सार्वधातुकलकारेषु के के लकाराः परिगण्यन्ते? लट्, लोट्, लङ्, विधिलिङ्। अन्ये सर्वे आर्धधातुकलकाराः इति उच्यन्ते। एवं वा? एवं तावत् व्यवहारः अस्ति। परन्तु एतेषाम् आर्धधातुकलकाराणां मध्ये शुद्ध आर्धधातुकलकाराः केचन, अन्ये तावत् विकर्ण आर्धधातुकलकाराः इति केचन। अवगतं वा? उदाहरणार्थं लुङ्लकारः। लुङ्लकारः यः अस्ति, लकारस्य स्थाने यः आदेशः भवति त आतां झ अथवा तिप्तस् झ इति, ते सार्वधातुकसंज्ञकाः एव। परन्तु मध्ये यः विकरणः भवति, लुङ्लकारे विकरणप्रत्ययः कीदृशः सः? सिच् अथवा चङ् अथवा अङ् इति, ते प्रत्ययाः आर्धधातुकसंज्ञकाः। एवं वा? लुङ्लकारे लृङ्लकारे तावत् किं भवति? लुट् लकारे च लादेशाः तावत् सार्वधातुकसंज्ञकाः, परन्तु विकरणाः मध्ये ये आगच्छन्ति, धातु लादेशानां मध्ये यः प्रत्ययः विधीयते अथवा ये प्रत्ययाः विधीयन्ते ते आर्धधातुकसंज्ञकाः सन्ति इति कारणेन लकाराणामपि आर्धधातुकत्वम् अस्ति। लकाराणामपि आर्धधातुकता वर्तते। आर्धधातुकलकारः इति व्यवहारः क्रियते। वस्तुतः लकारः आर्धधातुकसंज्ञकः नास्ति, विकरणः केवलः आर्धधातुकसंज्ञकः। एवं वा? परन्तु शुद्ध लकारस्यापि आर्धधातुकसंज्ञा वर्तते। कुत्र इति चेत् लिट्लकारस्य एवं आशीर्लिङ्लकारस्य। आशीर्लिङ्लकारः एवं लिट् लकारः, ते लकारस्यैव आर्धधातुकसंज्ञा वर्तते अत्र। अतः तेषां ये आदेशाः तिप्तस् झ इत्येवमादयः ते सर्वे आर्धधातुकसंज्ञकाः। अष्टाध्यायी वर्तते चेत् पश्यन्तु कृपया। तृतीयाध्यायस्य चतुर्थपादस्य अन्तिमं सूत्रम् अथवा लास्ट् बट् वन्। तिंशित् सार्वधातुकम् आर्धधातुकं शेषः लिट् च लिङाशिषि छन्दस्सुभयथा इति क्रमः। एवं वा? आम्। लब्धं वा एवं? तिङ् आदेशः एवं षित् आदेशः, षित् प्रत्ययः,
ते किं भवन्ति सार्वधातुकसंज्ञकाः भवन्ति तदनन्तरम् आर्धधातुकं शेषः अन्ये सर्वेपि धातोः विहिताः प्रत्ययाः आर्धधातुकसंज्ञकाः इति अस्मादनन्तरं लिट् च लिडादेशः यः भवति सः आर्धधातुकसंज्ञकः भवति तदनन्तरम् आशिषि लिङ् लिङ् आशिषि इति उक्तं लिङ्लकारः यः आशीर्विषये युक्तः लिङ्लकारः सोऽपि किं भवति आर्धधातुकसंज्ञकः भवति एतेन किं साधितम् एतेन लिट्लकारे विकरणप्रत्ययस्य उत्पत्तिरेव न भवति इति साधितम् अवगतं वा आम् आम् अतः लिट्लकारे विकरणप्रत्ययः कुतो न भवति इति चेत् इदमेव कारणं यतोहि लकारः एव स्वयम् आर्धधातुकसंज्ञकः अतः कर्तरिषप् इति न भवति अवगतं वा एवं स्थिते यत्र आशीर्लिङ्लकारे किं भवति आशीर्लिङ्लकारे यः उत्तमपुरुषः एकवचनम् उत्तमपुरुषस्य एकवचनं यदस्ति इट् सः इट् प्रत्ययः सार्वधातुकमपि इति सूत्रेण ङित्वं तस्य न सिद्ध्यति अतः ईदृशस्य आशीर्लिङ्लकारस्य उत्तमपुरुषस्य एकवचनस्य इट् इत्यस्य ङित्वं भवतु इत्येवमर्थं विज इट् इति सूत्रं स्यात् अवगतं वा उद्विजिषीय उद्वेजिषीय इति न स्यात् उद्विजिषीय इति स्यात् अन्यच्च कारणं वर्तते अतः युक्तञ्च उत्तमपुरुषस्य एकवचनस्य ग्रहणं न आगमस्य शङ्किता एवं वदति सः इदं युक्तम् अस्ति ममायं प्रश्नः सः युक्तः कथम् इति चेत् अर्थवद्ग्रहणेनानर्थकस्य इति परिभाषायाः अत्र सञ्चारो वर्तते विज इट् इति सूत्रम् अत्र इट् इति उत्तमपुरुष एकवचनस्य इट् इत्यस्यापि ग्रहणं कर्तुं शक्यते आगमस्यापि इट् इत्यस्य ग्रहणं कर्तुं शक्यते परन्तु अनयोर्मध्ये अर्थवत् कः अर्थवान् इट् कः इडागमः यः वर्तते सः किम् अर्थवान् अस्ति वा अर्थवान् नास्ति इडागमः अर्थवान् नास्ति उत्तमपुरुषस्य एकवचनस्य यः इट् अस्ति सः अर्थवान् अस्ति वा अर्थवान् अस्ति अर्थवद्ग्रहणेन अनर्थकस्य इति परिभाषायाः बलेन कस्य ग्रहणं स्यात् उत्तमपुरुषस्य प्रत्ययस्य ग्रहणं स्यात् एवं वा प्रत्ययस्य ग्रहणं स्यात् न तु आगमस्य इति एकं मम प्रश्नस्य पृच्छकः यः अस्ति तस्य कृते इदमेकं कारणमपि वर्तते इदमेकं तस्य शङ्कायाः पृष्ठभूमौ तावत् इदमेकं कारणमपि वर्तते अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषा वर्तते अतः अर्थवतः प्रत्ययस्य ग्रहणे इदं सूत्रं चरितार्थं भवेत् न तु अनर्थकस्य ईडागमस्य ग्रहणेन इति तस्य इदं कारणम् अन्यदपि उपोद्बलकं कारणं वदति सः प्रत्यय अप्रत्ययोः प्रत्ययस्यैव ग्रहणं कर्तव्यम् इति एका परिभाषा वर्तते अर्थवद्ग्रहणस्य इत्यस्यैव व्याख्यानरूपमिदं प्रत्ययाप्रत्ययोः एकः प्रत्ययः इट् इति प्रत्ययः अन्यः इट् इति आगमः अनयोर्मध्ये कस्य ग्रहणं कर्तव्यं प्रत्यय अप्रत्ययोर्मध्ये प्रत्ययस्यैव ग्रहणं कर्तव्यम् इति परिभाषा अपि वर्तते अतः आभ्यां परिभाषाभ्यां किं कृतं मम प्रश्नः युक्तियुक्तं वर्तते इति पृच्छकः वदति इट् इति प्रत्ययस्यैव ग्रहणं कुर्वन्तु न तु आगमस्य कथम् आगमस्य उदाहरणं प्रदर्श्यते किमिदं सूत्रं कथमिदम् आगमस्य व्याख्यानं कुर्वन्ति इति पृच्छकः पृष्ठे सति समाधाता किं वदति अथापि कथञ्चित्
आगमस्य इतः ग्रहणं स्यात् एवमपि तन्मात्रस्य एव ङित्वं लभ्यते न तु तदादेः प्रत्ययस्य तत् किम् इत्याह इडादि प्रत्ययो ङित् भवति इति पृच्छकः इतोपि अग्रे गच्छति पृच्छकः किं वदति अथापि कथञ्चित् आगमस्य ग्रहणं स्यात् भवतु नाम दुर्जनतोषन्यायेन भवद्मते अपि इट् इत्यस्य आगमस्यैव भवति ङित्वम् इति मन्यामहे तथापि केवलस्य इट् इति आगमस्य ङित्वं भवति परन्तु इडादि प्रत्ययस्य ङित्वं तु न सिद्ध्यति एवं वा लास्ट पॉइंट हाँ आप जो कह रहे हैं कि चलो मान लिया कि इट का यहाँ पर इडागम ये मान लेते हैं हाँ ऐसे मानने के बावजूद केवल इट ये जो आगम है सिर्फ इसी का भाव होगा न तो संपूर्ण प्रत्यय का इडादि प्रत्यय का हाँ यथा कथंचित वैसे तो देखा जाए तो इडागम को नित्वभाव करना तो असंभव है हाँ कैसे भी अगर किसी प्रकार से हम इडागम को कर लेते हैं नित्वभाव तो भी वो केवल इट को ही नित्वभाव करेगा न तो इडादि प्रत्यय को तो व्याख्या करते समय आप इडादि प्रत्ययः निभवति इति कथम उक्तं भवतः इडादि प्रत्ययः निभवति इति कथम उच्यते यद्यपि अत्र असंभवः इडादि प्रत्ययस्य इटः एव असंभवः यथा कथञ्चित् इटः ङित्वं वयं यत्र इडादि इट् प्रत्ययस्य ङित्वं यथा कथञ्चित् सम्पादयामः तथापि तदादि प्रत्ययस्य इडादि प्रत्ययस्य ङित्वद्भावः तावत् असंभवः एव कथम् इति चेत् समाधानं वदति एवं मन्यते वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति एकं सूत्रं वर्तते वा प्रथमपादस्य अन्तिमं सूत्रं अन्तिमं प्रकरणं वृद्धिर्यस्याचामादिस्तद्वृद्धं तदादीन च एङ् प्राचान्देशे तत्र अचाम् आदिः इति पदं तत्र मण्डूकप्लुतगत्या अत्र आनेष्यामः आदिशब्दस्य इत्यतः आदिग्रहणम् अनुवर्तते कुत्र विज इट् इत्यत्र यथा मण्डूकाः उत्प्लुत्य गच्छन्ति तद्वत् अनुवृत्तिः इति भाष्यकारः एकत्र वदति एवमत्र आदिपदः आदि इति पदं क्षम्यताम् आदिपदं यदस्ति वृद्धिर्यस्य अचाम् आदिस्तद्वृद्धम् इत्यत्र आदिः इति पदं तत्र उत्प्लुत्य विज इट् इत्यत्र आगच्छति तेन आदिशब्देन इट् विशिष्यते कीदृशः इट् आदिभूतः इट् इति इदानीम् आदिः इट् इति कस्य भवति विशेषणम् आगमस्य भवति वा अथवा प्रत्ययस्य भवति वा आदिः इति विशेषणस्य योगः कस्य भवति विशेषणयोगः आगमस्य कुतः प्रत्ययस्य न भवति क्योंकि ये जो आगम है प्रत्यय के पहले है नहीं तथा नास्ति अयम् इट् इति प्रत्ययः इट् इति आगमः कीदृशः अस्ति इति चेत् टित्वात् आदौ भवति इति आदिव्यपदेशः तस्य अस्ति टित्कितो यस्य उक्तौ तस्य क्रमात् आद्यन्तावयवौ स्तः इति कृत्वा तत्र टित् यः भवति इट् सः आदौ भवति इति आदिव्यपदेशः तस्य अस्ति अतः आदिः इति विशेषणम् इट् इत्यस्य सम्भवति परन्तु प्रत्ययस्य इट् इत्यस्य तावत् आदिव्यपदेशः नास्ति न च उत्तमपुरुषस्य एकवचनस्य आदित्वम् अस्ति किं तर्हि आगमस्य एव तस्मात् स एव गृह्यते अत्रापि टङ्कणदोषः जातः भवतु अवगतं वा विज इट् आम् अस्तु एतेन विजय इति सूत्रं संपन्नम् पहले स्लाइड में वो जो दो परिभाषा का प्रमाण देके उन्होंने बोले कि
उत्तम पुरुष का ईट ही होना चाहिए ऐसा बोले थे। हाँ। उसका रिप्लाई इसमें नहीं लिखा है। नहीं, वो यही है कि उनका जो तर्क है ये सही है। हाँ। या तो अर्थवत ग्रहण परिभाषा का आधार से लेंगे, या प्रत्यया प्रत्ययो हो प्रत्यय से ग्रहण, ये दोनों परिभाषा के आधार से इस सूत्र को देखा जाए तो यहाँ पर तो विजय इट सूत्र से आपको ईट प्रत्यय का ही ग्रहण करना है, हाँ। उत्तम पुरुष एकवचन का ही ग्रहण करना है। हाँ। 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 तो उन लोगों ने मान लिया कि आपका जो सवाल है ये सही है। हाँ। एवं मन्यते, हमारे यहाँ पर दोष है, तो हाँ। हमने इसका इडादि व्यपदेश का कैसे इंतजाम किया कि हमने आदि पद का यहाँ पर अनुवृत्ति ले आए। हाँ, ठीक है। आदि पद का अनुवृत्ति लाकर हाँ, ये इससे विशेषण कर दिया हमने ओके। कि इड जो है आदि, हाँ। इड आदि तो केवल इडागम ही हो सकता है, इड प्रत्यय तो हो नहीं सकता। तो जब दोनों संभव हो वहां ये दोनों परिभाषा संघटित हैं, संगठित होते हैं। यहाँ पर दोनों का संभव ही नहीं है। आपने आदि ये शब्द का विशेषण लाकर केवल और केवल आगम का ही संभव कर दिया। प्रत्यय तो वैसे आदि व्यपदेश, आदि ये विशेषण संगठित ना होने के कारण प्रत्यय तो अपने आप ही निकल गया। तो ये इनका समाधान है, एवं मन्यते। हाँ, वृद्धिर्यस्याचामादिस्तद्वृद्धम् इत्यतः आदि इति शब्दस्य अनुवृत्तिरस्ति इति कृत्वा तत्र समाधानम् उक्तम्। अवगतं वा? एतेन इदं सूत्रं सम्पन्नम्। अग्रे विभाषोर्णोः अनुवृत्तिः कस्य अस्ति? इट् इत्यस्य अस्ति, ङित् इत्यस्य च अस्ति। का वृत्तिः? इट् इति वर्तते। ऊर्णुय् आच्छादने इति धातोः अस्मात् परः इडादि प्रत्ययः विभाषा ङिद् भवति। ऊर्णुय् इति धातोः परः इडादि प्रत्ययः विभाषा ङिद् भवति। उदाहरणं क्षम्यताम्। एतावदेव लिखितं वा? ओ भवतु तर्हि। विज इट् विभाषोर्णोः अस्मात् परः इडादि प्रत्ययः ङिद् भवति इति उक्तम्। उदाहरणं किं प्रदर्शितम्? प्रोर्णुविता प्रोर्णविता इति रूपम्। प्रोर्णुविता प्रोर्णविता इत्यत्र प्रपूर्वक ऊर्णु इति धातोः इडादि त्रिच्, इडादौ त्रिचि किं भवति? ऊर्णु इति अस्ति। ऊर्णु इति वस्तुते तस्य ऊर्णु इति धातोः इडादौ त्रिचि प्रत्यये परे एकवारं गुणो भवति, तेन प्रोर्णो। प्र ऊर्णु इट् त्रिच् एवं स्थिते, प्र ऊर्णु इट् त्रिच् इति एवं स्थिते अग्रे किं भवति? ऊर्णु इत्यस्य उकारस्य गुणो भवति। यस्मिन् पक्षे ङित् नास्ति तथा गुणो भवति ऊर्णो इट् त्रिच्। अवादेशः ऊर्णव इता, ऊर्णविता प्रोर्णविता इति एवं रूपम्। यस्मिन् पक्षे गुणो न भवति तदा उवङ्गादेशो भवति। प्रोर्णुव इता, प्रोर्णुव इता प्रोर्णुविता इति रूपम्। इडादि प्रत्ययः एव इदं भवति, किं भवति? ङिद्वद् भवति। अतः ल्युट् प्रत्यये कृते प्रपूर्वक ऊर्णु धातोः ल्युट् प्रत्ययः रूपं किं भवति? प्रत्ययः अणादेशे कृते प्र ऊर्णु अण। अवादेशः प्रोर्णवनम्, प्रोर्णवनम्। अनियर् प्रत्यये कृते
प्रोर्णवनीयम् इति। पूर्णवणीयम्। प्रोर्णवनीयम् इत्येवं कृत्वा तत्र अस्ति। तेन विभाषोर्णोः इत्यपि समाप्तं। विभाषोर्णोः एतावदेव अत्र। अनन्तरं सार्वधातुकम् अपित् इति एकं सूत्रं वर्तते। इदं सूत्रं किञ्चित् व्याख्यानम् अपेक्षते। अतः अत्र पाठं समापयामः। विजयेट विभाषोर्णोः, ये दोनों सूत्र में अंगित अनित का अनुवृत्ति नहीं आ रहा है। अनुवृत्ति नहीं है, केवल पहले सूत्र में ही है। वो यंत्र नित भिन्न प्रत्यय जो है वो से केवल पहले सूत्र में, बाकी सारे सूत्रों में केवल नित का ही अनुवृत्ति है। निद्वत भवति, निद्वत भवति, निद्वत भवति। ये दो सूत्र जो हैं विजय इट और विभाषोर्णोः, ये सारे इडादि प्रत्ययों को निद्वत भाव करते चला जाता है। अवगतं वा? भवतु। अस्तु तर्हि धन्यवादाः।